नमो नमः। मणिका इति अभ्यासपुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं नवमम् अभ्यासं पठामः। अभ्यासस्य नाम अस्ति लोट्लकारः। अधोलिखितवाक्यानि अवधानेन पश्यन्तु। प्रथमे वाक्ये अत्र पिता पुत्रस्य कृते आदेशं ददाति। हे पुत्र, त्वं विद्यालयं गच्छ इति। एवमेव शिक्षकः वदति। सर्वे छात्राः सावधानाः तिष्ठन्तु। कोलाहलं न कुर्वन्तु। स्वामी सेवकं वदति, जलम् आनय। सेनानायकः सैनिकं वदति, शीघ्रं चल। एतेषु वाक्येषु रेखाङ्कितानि पदानि क्रियापदानि सन्ति, यथा गच्छ, तिष्ठन्तु, कुर्वन्तु, आनय इति। एतादृशानि क्रियापदानि लोट्लकारे भवन्ति। अधुना वयं लोट्लकारस्य क्रियापदानि विस्तरेण पठामः। लोट्लकारे परस्मैपदे क्रमशः प्रथमपुरुषे एकवचने तु, द्विवचने ताम्, बहुवचने च अन्तु इति प्रत्ययाः भवन्ति। मध्यमपुरुषे अ, तं, त इति प्रत्ययाः भवन्ति। उत्तमपुरुषे च आनि, आव, आम इति प्रत्ययाः भवन्ति। एतेषां प्रत्ययानां योजनेन क्रियापदानां निर्माणं भवति। यथा पठधातुना सह प्रथमपुरुषे तु इति योजनेन पठतु इति क्रियापदं भवति। ताम् इति योजनेन पठताम्, अन्तु इति योजनेन च पठन्तु इति रूपाणि भवन्ति। मध्यमपुरुषे अ इति योजनेन पठ, तम् इति योजनेन पठतम्, त इति योजनेन च पठत इति रूपाणि भवन्ति। उत्तमपुरुषे आनि इति योजनेन पठानि, आव इति योजनेन पठाव, आम इति योजनेन च पठाम इति रूपाणि भवन्ति। एतानि क्रियापदानि लोट्लकारे परस्मैपदे सन्ति। पठधातुवत् अन्यधातूनाम् अपि परस्मैपदे रूपाणि भवन्ति। यथा पठधातोः प्रथमपुरुषे पठतु, पठताम्, पठन्तु इति रूपाणि भवन्ति। तथैव लिखधातोः लिखतु, लिखताम्, लिखन्तु, क्रीडधातोः क्रीडतु, क्रीडताम्, क्रीडन्तु, कृधातोः करोतु, कुरुताम्, कुर्वन्तु, गम् धातोः गच्छतु, गच्छताम्, गच्छन्तु इति रूपाणि भवन्ति। एवं वयं लोट्लकारस्य क्रियापदानि दृष्टवन्तः। अधुना वयं लोट्लकारः केषु अर्थेषु भवति इति पठामः। लोट्लकारः षट्सु अर्थेषु भवति। एते षड् अर्थाः एवं भवन्ति। आज्ञा अर्थः, निमन्त्रण अर्थः, आमन्त्रण अर्थः, आशीर्वाद अर्थः, प्रश्न अर्थः, सामर्थ्य अर्थः च। इदानीं लोट्लकारस्य एतेषु अर्थेषु क्रमशः वाक्यप्रयोगं पश्यामः। लोट्लकारस्य प्रथमः अर्थः अस्ति आदेशार्थः, अर्थात् आज्ञाप्रदानम्। आदेशप्रदानाय क्रियापदेषु लोट्लकारः भवति। उदाहरणार्थं यथा शिक्षकः छात्राणां कृते आदेशं ददाति, सर्वे छात्राः सावधानाः तिष्ठन्तु।
कोलाहलं मा कुर्वन्तु, सर्वे नियमस्य पालनं कुर्वन्तु इत्यादि। अत्र तिष्ठन्तु, कुर्वन्तु इति एतानि क्रियापदानि सन्ति। एतेषाम् अन्ते अन्तु इति ध्वनिः श्रूयते। एतानि क्रियापदानि लोट् लकारे प्रथमपुरुषे बहुवचने सन्ति। एतानि क्रियापदानि अत्र आदेशार्थे प्रयुक्तानि सन्ति। यत्र आदेशस्य अभिप्रायः भवति तत्र लोट् लकारः भवति। आज्ञार्थे कानिचन वाक्यानि इतोपि पश्यन्तु। यथा छात्राः उत्तिष्ठत, उपविशत, हस्तौ उपरि कुरुत, हस्तौ अधः कुरुत, दक्षिणहस्तेन वामकर्णं स्पृशत, वामहस्तेन दक्षिणकर्णं स्पृशत, हस्तौ अधः कुरुत, उच्चैः हसत, हस्तौ शिरसि स्थापयत इति। अधुना एतेषु वाक्येषु क्रियापदानां चयनं कुर्मः। प्रथमं वाक्यम् अस्ति छात्राः उत्तिष्ठत, उपविशत इति। पश्यन्तु, अत्र शिक्षकः व्यायामं कारयति। सः छात्रेभ्यः आदेशं ददाति, उत्तिष्ठत, उपविशत इति। अत्र अन्ते अत इति ध्वनिः श्रूयते। अत इति ध्वनिः लोट् लकारे मध्यमपुरुषे बहुवचने श्रूयते किल? अतः अत्र उत्तिष्ठत, उपविशत इति क्रियापदद्वयं लोट् लकारे मध्यमपुरुषबहुवचने अस्ति। एवमेव अन्येषु वाक्येषु अपि कुरुत, स्पृशत, स्पृशत, कुरुत, हसत, स्थापयत इत्यादीनि क्रियापदानि लोट् लकारस्य मध्यमपुरुषस्य बहुवचने सन्ति। अधुना लोट् लकारस्य निमन्त्रण अर्थं पठामः। निमन्त्रणम् इत्युक्ते निमन्त्रणप्रदानम्। निमन्त्रणदानाय लोट् लकारस्य प्रयोगः भवति। यथा अद्य भवान् मम गृहे भोजनं करोतु इति। अत्र करोतु इति क्रियापदम् अस्ति। करोतु इति पदं लोट् लकारे प्रथमपुरुषे एकवचने भवति। अत्र कश्चन जनः स्वमित्राय भोजनं कर्तुं निमन्त्रणं ददाति। अतः अत्र लोट् लकारस्य निमन्त्रणार्थः अस्ति। निमन्त्रणार्थस्य अन्यानि वाक्यानि पश्यन्तु। यथा आगच्छ मित्र, मिलित्वा एव खेलं पश्याव। अत्र बालकः खेलं द्रष्टुं स्वमित्राय निमन्त्रणं ददाति। अतः आगच्छ, पश्याव इति क्रियापदद्वयं लोट् लकारे निमन्त्रणार्थे अस्ति। एवमेव विवाहं प्रति सर्वाणि मित्राणि आगच्छन्तु। अस्मिन् वाक्ये युवकः विवाहं प्रति आगन्तुं निमन्त्रणं ददाति। अत्र आगच्छन्तु इति क्रियापदं निमन्त्रणार्थे अस्ति। अन्यद्वाक्यम् अस्ति भो दूत, आसनं स्वीकुरु। अत्र राजा दूताय आसनं स्वीकर्तुं निमन्त्रणं ददाति। अत्र स्वीकुरु इति लोट् लकारस्य प्रयोगः क्रियते। अधुना अत्र लिखितं श्लोकं पठन्तु। निन्दन्तु नीतिनिपुणाः यदि वा स्तुवन्तु, लक्ष्मीः समाविशतु गच्छतु वा यथेष्टम्, अद्यैव वा मरणमस्तु युगान्तरे वा, न्यायात् पथः प्रविचलन्ति पदन्नधीराः इति। इदानीम् अस्मिन् श्लोके लोट् लकारस्य
क्रियापदानां चयनं कुर्मः। श्लोकस्य प्रथमा पङ्क्तिः अस्ति निन्दन्तु नीतिनिपुणाः यदि वा स्तुवन्तु इति। अत्र क्रियापदद्वयम् अस्ति, निन्दन्तु स्तुवन्तु इति। एतयोः अन्ते अन्तु इति ध्वनिः श्रूयते। अन्तु इति ध्वनिः लोट्लकारे प्रथमपुरुषे बहुवचने श्रूयते किल। अतः अत्र निन्दन्तु स्तुवन्तु इति पदद्वयं लोट्लकारस्य प्रथमपुरुषे बहुवचने अस्ति। श्लोकस्य द्वितीया पङ्क्तिः अस्ति लक्ष्मीः समाविशतु गच्छतु वा यथेष्टम् इति। समाविशतु गच्छतु इति क्रियापदद्वयम् अस्ति। एतयोः अन्ते तु इति ध्वनिः श्रूयते। तु इति ध्वनिः लोट्लकारस्य प्रथमपुरुषस्य एकवचने श्रूयते। अतः अत्र समाविशतु गच्छतु इति क्रियापदद्वयं लोट्लकारस्य प्रथमपुरुषस्य एकवचने अस्ति। एवमेव अद्यैव वा मरणम् अस्तु युगान्तरे वा इति अग्रिमा पङ्क्तिः। अस्यां पङ्क्तौ अस्तु इति क्रियापदं लोट्लकारस्य प्रथमपुरुषस्य एकवचने अस्ति। अन्तिमा पङ्क्तिः न्यायात् पथः प्रविचलन्ति पदं न धीराः इति। अत्र प्रविचलन्ति इति क्रियापदम् अस्ति। प्रविचलन्ति इति पदं लट्लकारे भवति, लोट्लकारे न भवति। अधुना लोट्लकारस्य आमन्त्रणार्थं पठामः। आमन्त्रणम् अर्थात् प्रार्थनापूर्वकम् आह्वानम्। एतत् वाक्यम् अवधानेन पश्यन्तु। मन्त्री वदति देशस्य कृते जीवतु। अत्र नेता जनतायाः आह्वानं करोति। वाक्ये जीवतु इति क्रियापदम् अस्ति। जीवतु इति क्रियापदम् अत्र आमन्त्रणार्थे अस्ति। एवमेव अन्यानि उदाहरणानि पश्यन्तु। भक्तः वदति हे देव मां रक्ष, दुष्टान् जय। साधुः वदति सर्वे दुर्जनस्य संसर्गं त्यजन्तु, सज्जनस्य सङ्गतिं कुर्वन्तु, सर्वदा सत्यं वदन्तु इत्यादि। एतानि वाक्यानि अपि आमन्त्रणार्थे सन्ति। अत्र रक्ष, जय, त्यजन्तु, कुर्वन्तु, वदन्तु एतानि क्रियापदानि लोट्लकारे सन्ति। एतानि अत्र आमन्त्रणार्थे प्रयुक्तानि सन्ति। आमन्त्रणप्रदानाय वाक्ये कृपया इति शब्दस्य प्रयोगः अपि भवति। यथा कृपया देशसेवां कुर्वन्तु, कृपया भोजनं कुर्वन्तु, कृपया धूम्रपानं मा कुर्वन्तु, कृपया स्वास्थ्यं रक्षन्तु इत्यादि। एवं वयं लोट्लकारस्य आमन्त्रणम् इति अर्थं किञ्चित् ज्ञातवन्तः। अधुना आशीर्वादार्थे लोट्लकारं पठामः। मित्राणि, आशीर्वादप्रदानाय लोट्लकारस्य प्रयोगः भवति। यथा माता पुत्रस्य कृते आशीर्वादं वदति गच्छ, विजयी भव। अत्र भव इति क्रियापदम् अस्ति। भूधातोः लोट्लकारे मध्यमपुरुषे एकवचने भव इति क्रियापदं भवति। अत्र भव इति क्रियापदम् आशीर्वादप्रदानाय प्रयुक्तम् अस्ति। वाक्ये गच्छ इत्यपि क्रियापदम् अस्ति, परन्तु एतत् आज्ञार्थे अस्ति। एवमेव कानिचन वाक्यानि इतोपि पश्यन्तु।
शिवाः सन्तु ते पन्थानः सदारपुत्रः जीवतु आयुष्मान् भव चिरञ्जीव यशस्वी भव इत्यादि एतेषु वाक्येषु सन्तु जीवतु भव जीव भव इति एतानि क्रियापदानि लोट्लकारे आशीर्वादार्थे सन्ति। अधुना अनुजस्य कृते वर्धापनपत्रं लिखामः। वयं विविधसन्दर्भेषु वर्धापनपत्राणि प्रेषयामः किल? तत्र वयं शुभाशयवचनानि लिखामः खलु? तादृशानि वाक्यानि अपि लोट्लकारे भवन्ति। उदाहरणार्थं पश्यन्तु। अनुजा, अद्य भवतः जन्मदिवसः, चिरञ्जीवतु। आयुष्मान् भव। वैवाहिकजीवनं सुखमयं भवतु। त्वं परीक्षायां प्रथमश्रेण्याम् उत्तीर्णः भव। जीवने उच्चपदं प्राप्नोतु। भगवान् सर्वदा भवतः रक्षां करोतु। तव जीवनं मङ्गलमयं भवतु। नववर्षम् आनयतु हर्षम्। एतानि वाक्यानि आशीर्वादार्थे सन्ति। अत्र एकः ज्येष्ठः भ्राता स्वानुजाय आशीर्वादं ददाति। अत्र जीवतु, भव, भवतु, भव, प्राप्नोतु, करोतु, भवतु, आनयतु इति एतानि क्रियापदानि सन्ति। एतानि क्रियापदानि अत्र आशीर्वादप्रदानाय प्रयुक्तानि सन्ति। अधुना लोट्लकारस्य प्रश्नः इति अर्थं पश्यामः। प्रश्नकरणाय अपि लोट्लकारस्य प्रयोगः भवति। यथा, महोदय, किम् अहम् अन्तः आगच्छानि? अस्मिन् वाक्ये छात्रः अनुमतिं स्वीकर्तुं प्रश्नं करोति। अस्मिन् वाक्ये आगच्छानि इति क्रियापदम् अस्ति। आगच्छानि इति पदं लोट्लकारे उत्तमपुरुषे एकवचने भवति। अत्र आगच्छानि इति क्रियापदं प्रश्नकरणाय प्रयुक्तम् अस्ति। अधुना मञ्जूषायां प्रदत्तक्रियापदैः रिक्तस्थानानां पूर्तिं कुर्वन्तु। उदाहरणाय प्रथमं वाक्यम् अस्ति, आचार्ये, किम् अहं बहिर्गच्छानि इति। अत्र बालकः बहिः गन्तुं पृच्छति। वाक्ये अहम् इति उत्तमपुरुष एकवचनकर्तृपदम् अस्ति। अतः गच्छानि इति क्रियापदम् अपि लोट्लकारे उत्तमपुरुषे एकवचने अस्ति। अत्र गच्छानि इति क्रियापदं प्रश्नार्थे अस्ति। एवमेव अन्येषु वाक्येषु अपि उचितक्रियापदानि लिखामः। द्वितीयं वाक्यम् अस्ति, आचार्ये, किमहम् इत्यादि। मञ्जूषायाम् आनयानि, लिखानि, प्रोञ्छयानि, प्रविशानि इति एतानि क्रियापदानि सन्ति। आनयानि अर्थात् लाऊं, लिखानि अर्थात् लिखूं, प्रोञ्छयानि अर्थात् पोंछूं, प्रविशानि अर्थात् प्रवेश करूं। अत्र बालकः अन्तः प्रवेशाय प्रश्नं पृच्छति। अतः अत्र प्रविशानि इति क्रियापदं रिक्तस्थाने लिखामः। किमहम् अन्तः प्रविशानि इति वाक्यं भवति। तृतीये वाक्ये बालकः जलम् आनेतुं प्रश्नं करोति। अतः अत्र आनयानि इति क्रियापदं लिखामः। किमहं जलम् आनयानि इति वाक्यं भवति। अग्रे वाक्यम् अस्ति,
आचार्ये किम् अहं सुधाखण्डेन इत्यादि। अत्र बालकः लेखितुं प्रश्नं करोति, अतः अत्र लिखानि इति क्रियापदं लिखामः। किमहं सुधाखण्डेन लिखानि इति वाक्यं भवति। आचार्ये किमहं श्यामपट्टम् इत्यादि अन्तिमं वाक्यम् अस्ति। वदन्तु अत्र किं क्रियापदं लिखामः? सम्यक्, अत्र प्रोञ्छयानि इति क्रियापदं लिखामः। किमहं श्यामपट्टं प्रोञ्छयानि इति वाक्यं भवति। एवं प्रकारेण वयं पश्यामः यत् एतेषु वाक्येषु सर्वत्र प्रश्नं कर्तुं लोट्लकारस्य प्रयोगः कृतः अस्ति। अधुना वयं लोट्लकारस्य सामर्थ्यम् इति अर्थं पश्यामः। एतानि वाक्यानि ध्यानेन पश्यन्तु। हनुमान् वदति, सिन्धुम् अपि शोषयामि, समुद्रस्य पारं गच्छामि, रावणं जहामि, सीताम् आनयामि इत्यादि। अत्र हनुमान् स्वकीयं सामर्थ्यं प्रकटयति। एतेषु वाक्येषु शोषयामि, गच्छामि, जहामि, आनयामि एतानि क्रियापदानि सन्ति। एतानि क्रियापदानि लोट्लकारे उत्तमपुरुषे एकवचने सन्ति। एतानि क्रियापदानि अत्र सामर्थ्यं वक्तुं प्रयुक्तानि सन्ति। एवं सामर्थ्यप्रकटनाय वाक्ये लोट्लकारस्य प्रयोगः भवति। अधुना केषाञ्चित् मिश्रितप्रश्नानाम् अभ्यासं कुर्मः। अधोलिखितं संवादं ध्यानेन शृण्वन्तु। नमस्ते महेश, स्वागतम्। आगच्छतु, उपविशतु। एते छात्राः किं कुर्वन्ति? एते निबन्धं लिखन्ति, केचित् तु चर्चां कुर्वन्ति। बालिकाः कथां शृण्वन्ति, अन्याः बालाः च प्रश्नान् पृच्छन्ति। किम् अहं प्रविशामि? सुरेश, आगच्छ, प्रविश, अत्र उपविश। भो बालकाः, सम्भाषणं लेखनं च समाप्तं वा? तर्हि भवन्तः चर्चां कुर्वन्तु। भो बालिकाः, कथाश्रवणं समाप्तं वा? भवत्यः अधुना प्रश्नान् पृच्छन्तु। किम् अहमपि कथां लिखामि? लिख, त्वम् अपि कथां लिख। किम् अहं गच्छामि? क्षणं तिष्ठ। भो बालाः, यूयं ध्यानेन पठत। अहं सम्प्रत्येव आगच्छामि। वयं सर्वे पठामः। अधुना वयम् अस्मिन् संवादे लोट्लकारस्य क्रियापदानि पश्यामः। संवादस्य प्रथमं वाक्यम् अस्ति, नमस्ते महेश, स्वागतम्, आगच्छतु, उपविशतु इति। वाक्ये आगच्छतु, उपविशतु इति क्रियापदद्वयम् अस्ति। अधुना वदन्तु, एतयोः क्रियापदयोः अन्ते किं श्रूयते? सत्यम्, अत्र अन्ते तु इति ध्वनिः श्रूयते। तु इति ध्वनिः लोट्लकारे कस्मिन् पुरुषे कस्मिन् वचने भवति? सम्यक्, तु इति ध्वनिः लोट्लकारे प्रथमपुरुषे एकवचने भवति। तर्हि आगच्छतु, उपविशतु इति क्रियापदद्वयं कस्मिन् पुरुषे कस्मिन् वचने अस्ति? समीचीनम्, आगच्छतु, उपविशतु इति क्रियापदद्वयं लोट्लकारे प्रथमपुरुषे एकवचने अस्ति। संवादे लोट्लकारस्य अग्रिमं क्रियापदं कस्मिन् वाक्ये अस्ति इति पश्यामः। किम् अहं प्रविशामि इत्यस्मिन् वाक्ये
प्रविशानि इति क्रियापदं लोट्लकारे अस्ति। अत्र उत्तमपुरुषः एकवचनं च अस्ति। एवमेव सुरेश आगच्छ प्रविश अत्र उपविश इति वाक्ये आगच्छ प्रविश उपविश इति एतानि क्रियापदानि लोट्लकारे मध्यमपुरुषे एकवचने सन्ति। एवमेव कुर्वन्तु पृच्छन्तु इति पदद्वयम् अपि लोट्लकारस्य प्रथमपुरुषे बहुवचने अस्ति। संवादस्य अग्रिमेषु वाक्येषु लिखानि, लिख, गच्छानि, तिष्ठ, पठत इत्यादीनि क्रियापदानि लोट्लकारे क्रमशः उत्तमपुरुषे एकवचने, मध्यमपुरुषे एकवचने, उत्तमपुरुषे एकवचने, मध्यमपुरुषे एकवचने, मध्यमपुरुषे बहुवचने च सन्ति। अधोलिखितं श्लोकं ध्यानेन शृण्वन्तु। तृष्णां छिन्धि भज क्षमाम्, जहि मदं पापे रतिं मा कृथाः। सत्यं ब्रूहि अनुयाहि साधु पदवीं, सेवस्व विद्वज्जनम्। मान्यान् मानय विदुषोऽप्यनुनय, प्रच्छादय स्वान् गुणान्। कीर्तिं पालय दुःखिते कुरु दयाम्, एतत् सतां चेष्टितम्। इदानीम् अस्मिन् श्लोके यानि लोट्लकारस्य क्रियापदानि सन्ति तानि रेखाङ्कितानि कुर्वन्तु। प्रथमायां पङ्क्तौ छिन्धि, भज, जहि एतानि क्रियापदानि सन्ति। एतानि क्रियापदानि लोट्लकारस्य मध्यमपुरुषे एकवचने सन्ति। द्वितीयायां पङ्क्तौ ब्रूहि, अनुयाहि, सेवस्व इति एतानि पदानि लोट्लकारे सन्ति। एतानि क्रियापदानि लोट्लकारस्य मध्यमपुरुषस्य एकवचने सन्ति। तृतीयायां पङ्क्तौ मानय, अनुनय, प्रच्छादय इति एतानि क्रियापदानि लोट्लकारे सन्ति। एतानि अपि मध्यमपुरुषस्य एकवचने सन्ति। अन्तिमे वाक्ये पालय, कुरु इति क्रियापदद्वयं लोट्लकारे अस्ति। एतत् लोट्लकारे मध्यमपुरुषे एकवचने अस्ति। अस्मिन् श्लोके एकवारं पुनः क्रियापदानि पश्यन्तु। यथा छिन्धि, भज, जहि, ब्रूहि, अनुयाहि, सेवस्व, मानय, अनुनय, प्रच्छादय, पालय, कुरु एतानि क्रियापदानि सन्ति। एतानि लोट्लकारे मध्यमपुरुषे एकवचने सन्ति। अत्र भज, मानय, अनुनय, प्रच्छादय, पालय एतेषां क्रियापदानाम् अन्ते मध्यमपुरुषस्य अ इति प्रत्ययः अस्ति। किन्तु छिन्धि, जहि, ब्रूहि, अनुयाहि, कुरु इत्यादि क्रियापदानाम् अन्ते अ इति प्रत्ययः नास्ति। अर्थात् एतेषां क्रियापदानां रूपाणि पठधातुवत् न भवन्ति। एतानि विशिष्टानि क्रियापदानि सन्ति। श्लोके सेवस्व इति क्रियापदं लोट्लकारे आत्मनेपदे अस्ति। सेवस्व इत्यत्र सेव इति आत्मनेपदी धातुः अस्ति। अस्य लोट्लकारे सेवतां, सेवेतां, सेवन्तां, सेवस्व, सेवेथां, सेवध्वं, सेवै, सेवावहै, सेवामहै इति रूपाणि भवन्ति।
लोट्लकारे आत्मनेपदे क्रियापदानाम् अन्ते क्रमशः प्रथमपुरुषे ताम् एताम् अन्ताम्, मध्यमपुरुषे स्व एथाम् ध्वम्, उत्तमपुरुषे च ऐ आवहै आमहै इति ध्वनिः श्रूयते। इदानीम् अधोलिखिते संवादे रिक्तस्थानानि क्रियापदैः पूरयन्तु। पश्यन्तु, अत्र भिक्षुकपथिकयोः मध्ये सम्भाषणं दत्तम् अस्ति। अस्मिन् सम्भाषणे मध्ये मध्ये रिक्तस्थानानि त्यक्तानि सन्ति। अस्माभिः एतेषु वाक्येषु रिक्तस्थाने लोट्लकारस्य क्रियापदं योजनीयम् अस्ति। क्रियापदानां कृते मूलधातुः प्रकोष्ठे प्रदत्तः अस्ति। यथा प्रथमवाक्यम् अस्ति भवान् मह्यम् एकं पणम् इत्यादि। अस्य समक्षं दा इति लिखितम् अस्ति, अर्थात् अत्र रिक्तस्थाने दा धातोः क्रियापदं लेखनीयम् अस्ति। अत्र भवान् इति कर्तृपदं प्रथमपुरुषे एकवचने अस्ति, अतः क्रियापदम् अपि प्रथमपुरुषे एकवचने भविष्यति। दा इति धातोः लोट्लकारे ददातु, दत्ताम्, ददतु, देहि, दत्तं, ददत, ददानि, दद्व, दद्म इति रूपाणि भवन्ति। अत्र प्रथमपुरुष एकवचने ददातु इति क्रियापदं भवति, अतः रिक्तस्थाने ददातु इति लिखामः। भवान् मह्यम् एकं पणं ददातु इति वाक्यं भवति। एवमेव अन्यानि वाक्यानि पूरयामः। द्वितीयं वाक्यम् एवं भवति, त्वं तु युवा, कथं याचसे किञ्चित् कार्यम् इत्यादि। अत्र रिक्तस्थाने कृधातोः क्रियापदम् अपेक्षितम् अस्ति। अत्र कस्य पुरुषस्य क्रियापदम् आगच्छेत्? वाक्ये त्वम् इति कर्तृपदं मध्यमपुरुषस्य एकवचने अस्ति, अतः क्रियापदम् अपि मध्यमपुरुषस्य एकवचने एव भवेत्। कृधातोः लोट्लकारे मध्यमपुरुषस्य एकवचने कुरु इति क्रियापदं भवति। रिक्तस्थाने स्थापयामः। कथं याचसे किञ्चित् कार्यं कुरु इति वाक्यं भवति। किम्? मम सकाशे धनं नास्ति इति अग्रिमं वाक्यम् अस्ति। अस्मिन् वाक्ये अपि कृधातोः रूपं लेखनीयम् अस्ति। अत्र उत्तमपुरुषस्य एकवचनरूपं लेखनीयम् अस्ति। कृधातोः लोट्लकारे उत्तमपुरुषे एकवचने करवाणि इति रूपं भवति। किं करवाणि? मम सकाशे धनं नास्ति इति वाक्यं भवति। एवमेव चतुर्थवाक्ये अपि दाधातोः मध्यमपुरुषस्य एकवचनं देहि इति पदं लिखामः। रे भिक्षुक, स्वहस्तं कर्तित्वा मह्यं देहि, अहं धनं ददामि इति वाक्यं भवति। पञ्चमे वाक्ये दाधातोः लोट्लकारस्य उत्तमपुरुषस्य एकवचनं ददानि इति क्रियापदं लिखामः। कथं ददानि इति वाक्यं भवति। अन्तिमवाक्ये त्यज धातुः अस्ति। अत्र त्यज धातोः लोट्लकारस्य मध्यमपुरुषस्य एकवचनरूपं लेखनीयम् अस्ति। त्यज धातोः लोट्लकारे त्यजतु, त्यजताम्, त्यजन्तु, त्यज, त्यजतं, त्यजत, त्यजानि, त्यजाव, त्यजाम इति रूपाणि भवन्ति। अत्र मध्यमपुरुष एकवचने त्यज इति रूपं भवति। अतः
रिक्तस्थाने त्यज इति क्रियापदं लिखामः। इदानीं त्यज भिक्षावृत्तिम् इति वाक्यं भवति। एवं वयम् अस्मिन् पाठे पठितवन्तः यत् लोट्लकारः 6 अर्थेषु प्रयुज्यते, यथा आदेशार्थे, निमन्त्रणार्थे, आमन्त्रणार्थे, आशीर्वादार्थे, प्रश्नार्थे, सामर्थ्यार्थे च। लोट्लकारे परस्मैपदे क्रियापदानाम् अन्ते प्रायः एकवचने तु, द्विवचने ताम्, बहुवचने अन्तु इति ध्वनिः श्रूयते, यथा पठधातोः पठतु, पठताम्, पठन्तु इति रूपाणि भवन्ति। मध्यमपुरुषे अ, तम्, त इति ध्वनिः श्रूयते, यथा पठ, पठतम्, पठत। उत्तमपुरुषे आनि, आव, आम इति ध्वनिः श्रूयते, यथा पठानि, पठाव, पठाम इति। लोट्लकारे आत्मनेपदे प्रायः प्रथमपुरुषे एकवचने ताम्, द्विवचने एताम्, बहुवचने अन्ताम् इति ध्वनिः श्रूयते, यथा सेवधातोः सेवताम्, सेवेताम्, सेवन्ताम् इति रूपाणि भवन्ति। मध्यमपुरुषे स्व, एथाम्, ध्वम् इति ध्वनिः श्रूयते, यथा सेवस्व, सेवेथाम्, सेवध्वम् इति। उत्तमपुरुषे ऐ, आवहै, आमहै इति ध्वनिः श्रूयते, यथा सेवै, सेवावहै, सेवामहै इति। सुहृदः, एतावता 9मः अभ्यासः समाप्तः। अग्रिमपाठे पुनः मिलामः। धन्यवादः।